केचरणां भुजं संसारान्नवसंमग्नजातु संतारपोतकम् श्रीमदकलङ्कपरिपूर्णशशिकोटि श्रीधरमनोहरसदापटलकान्ता वालय कृपालय भवाम्बुधि निमग्नम् दैत्यपरकारनरसिंहनरसिंह पादकमलावनतपातकिजनाना पादकदवानलपतत्रिवरकेतो भावनपरायणभवार्तिघनयाम पाहि कृपजैव नरसिंह नरसिंह पुङ्गनखपङ्क्तिदलितासुरवनाशुक् पङ्कनवकुङ्कुमविपङ्किलमहोरहः पण्डितनिधानकमलालय नमस्ते पङ्कजनिषण्ण नरसिंह नरसिंह मौलिषिविभूषणविवामरमराणां योगिहृदयेषु च शिरःसु निगमानाम् राजदरविन्दरुचिरल्मरयुगं ते नरसिंह नरसिंह वारिकविलोचनमदन्ति मदसाय क्लेशविवशीकृतसमस्तकरणाय ये किरमया सह शरण्यविहगाना नाथमधुह्य नरसिंह नरसिंह हाट महागणाधिपतये नमः पुरुषसूक्तम् ॐ तच्छयुर्योरावृणीमहे दातुं यज्ञाय दातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः सहस्रशीर्षा पुरुषः सहस्राक्षसहस्रपाद् स भूमिं विश्वतो भृत्वा अत्यतिष्ठद्दशाम्बुलम् पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यम् उदानुरस्वस्येजालः यदङ्गनातिरोहति एतावानस्य महिमा अगोर्ज्यायागुश्च पुरुषः आरोहस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोऽध्वबुधैः पुरुषः स्येह भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि तस्माद्विराजायत विराजो अधिपुरुषः स जातो अत्यविच्यत Thank you.
Thank you.